અવરડભના ડિજિટલ મીડિયા પ્લેટફોર્મ પરથી કરો કુબેર દાદાના દિવ્ય અભિષેકના દર્શન। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवर्धमूर्तये नमः। नमस्ते रुद्रमन्यवभूतोदधिकवे नमः। बाहुभ्यां तदे नमः। जाते रुद्रशिवा तनूरघोरा पापकाजिनी तयानस्तन्वाशन्तमया गिरिशन्ताभिजागते जामि खुङ्गिरिशन्तस्ते बिभर्गस्तवे शिवाङ्गिरधृतां कुरुमाय। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवर्धमूर्तये नमः। नमस्ते रुद्रमन्यवभूतोदधिकवे नमः। बाहुभ्यां तदे नमः। जाते रुद्रशिवा तनूरघोरा पापकाजिनी तयानस्तन्वाशन्तमया गिरिशन्ताभिजागते जामि खुङ्गिरिशन्तस्ते बिभर्गस्तवे शिवाङ्गिरधृतां कुरुमाय।